विष्णुं भवभयहरं सर्वलोकैकनाथम् विश्वाकारं गगनसदृशं मेघवर्णं शुभांगम् ब्रह्मरूपाय चिन्मयाय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि हृदयकमला प्रकाशकम् ब्रह्मण्यो ब्रह्मकृद् ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मप्रियः महाक्रमो महाकर्म मङ्गलम् जय मङ्गलम् महातेज महोरग महाक्रतुर्महायज्वा महायज्ञो महाहविस्तव्यस्तव प्रिय स्तोत्रम् स्तुतिस्तोता च भगवान् भक्ता पालन तत्परा वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् विश्वाकारं गगनसदृशं मेघवर्णं शुभांगम् ब्रह्मरूपाय चिन्मयाय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि हृदयकमला प्रकाशकम् रणप्रियः सिद्धः शान्तिदः स्रष्टा कुमुदः कुवलशयः गोहितो गोपतिर्गोपा वृषभाक्षो वृषप्रिय शरणागतवत्सलाय विष्णवे नमो नमः अनिवर्ती निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधररूपाय हरये मङ्गलम् जय मङ्गलम् श्रीधर श्रीश श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः कमलाकान्तरूपाय नमस्ते परमात्मने स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरो विजितात्मविधेयात्मा सत्कीर्तिश्चिन्न संशयः ज्ञानमुद्रारूपाय गोविन्दाय नमो नमः वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् विश्वाकारं गगनसदृशं मेघवर्णं शुभांगम् ब्रह्मरूपाय चिन्मयाय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि हृदयकमला प्रकाशकम् उदीर्णः सर्वतः शुकुरनीशशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः सर्वसिद्धिः प्रदातारं केशवं प्रणमाम्यहम् अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो ये प्रतिरथ प्रद्युम्नो ये मितविक्रमः कालनेमिनि हन्ता च जय जय हे जनार्दन वीरशौरिर्जनेश्वर त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः
इति नामशतकं चतुर्थं पूर्णं भक्तिदायकम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् ब्रह्मरूपाय चिन्मयाय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि हृदयकमला प्रकाशकम् लोकः समस्तः सुखिनो भवन्तु श्रीकृष्णार्पणमस्तु। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् ब्रह्मरूपाय चिन्मयाय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि हृदयकमलप्रकाशकम् ब्रह्मण्यो ब्रह्मकृद् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मप्रियः महाक्रमो महाकर्मा मङ्गलं जय मङ्गलम् महातेजा महोडग महाक्रतुर्महायजा महायज्ञो महाहविस्तव्यस्तव प्रियः स्तोत्रम् स्तुतिस्तोता च भगवान् भक्तपालनान तत्परः वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् रणप्रियसिद्धः शान्तिदः स्रष्टा कुमुदः कुवलशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः शरणागतवत्सलाय विष्णवे नमो नमः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिदिव श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधररूपाय हरये मङ्गलं जय मङ्गलम् श्रीधः श्रीशः श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमायलोकत्रयाश्रयः कमलाकान्तरूपाय नमस्ते परमात्मने स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरुः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः ज्ञानमुद्रारूप
विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः सर्वसिद्धिः प्रदातारं केशवं प्रणमाम्यहम् अर्चिष्मानर्चितः कुङ्कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो मे प्रतिरथ प्रद्युम्नो मे मितविक्रमः कालनेमिनिहन्ता च जय जय हे जनार्दन वीरशौरिर्जनेश्वर त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः इति नामशतकं चतुर्थं पूर्णं भक्तिदायकम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् मेघवर्णं शुभाङ्गम् योकः समस्तः सखिलो भरन्तु।